श्रीमात्रे नमः। उमासहस्रं पञ्चविंशस्तबकः। कन्याकुमारी सुतरां वदान्या मान्या समस्त्यैः प्रकृतेरनन्या आक्षेपकं सागरबुद्बुदानां हासं विधत्तां जगतः सुखाय रक्षस्व चेतो मदमत्सराधेः भिक्षस्व काले तनुरक्षणाय वीक्षस्व रामेशवधूपदाब्जं मोक्षस्व लाभे यदि तेऽभिलाषः लोकस्व दूरीकृतभक्तशोकं हालस्य नाधेक्षणपुण्यपाकं भीतिः सखे चेद्भवतः पवित्रं ज्योतिर्विशेषं जलचारिनेत्रं यो लोकते तामखिलाण्डराज्ञी मज्ञानविध्वंसविधानविज्ञाम् अम्बां परां जीवनलिङ्गशक्तिं भूयः सकायं न भवे लभेता बिभ्रत्सहस्रं च मुखानि शक्तो वक्तुं गुणान् कः कमलालयस्य जन्मापि यत्र प्रभवेज्जनानां मुक्त्यै मुनीनामपि दुर्लभायै व्याघ्राङ्घ्रिवाताशनपूजितस्य नाट्यस्थलीनायिकया शिवस्य नेत्रध्वभाजा शिवकामयावो मित्राणि कामः फलिनो भवन्तु आलोकते पीतकुचामयित्वा मालोलचित्तामरुणाचलेयः निर्वेदवान् पर्वसुधांशुवक्त्रे सर्वे वशे तस्य भवन्ति कामाः यः कुण्डलीपट्टनराजधानी मालोकते कामभिकृत्तमस्तां निस्सारमानन्दकथाविहीनं संसारमेतं स जहाति बुद्ध्या दृष्ट्वा वधूमादिपुरीश्वरस्य यो लोचनारोचकमाधुनोति तस्यान्तरङ्गं धुतसर्वसङ्घं भूयो भवारोचकमावृणोति काञ्चीरमण्याः कुरुतां गृहस्थे क्वाणैर्मुदं कामपि किङ्किणीणां काञ्चीभुवः पुण्यपुरी यतीन्द्र त्वामम्बिकानामरवैर्धिनोतु श्रीकालहस्तिस्थलदर्शनस्य कैलासवीक्षां पुनरुक्तिमाहुः ज्ञानं प्रदातुं चरणाश्रितेभ्यो ज्ञानाम्बिका यत्र निबद्धदीक्षा श्रीशैलशृङ्गस्य विलोकनेन सङ्गेन हीनो भविता मनुष्यः धामास्ति यत्र भ्रमरालकायाः शान्तं भ्रमद्धद्भ्रमराम्बिकायाः तीरे विपश्चिद्वरपश्चिमाब्धेर्गोकर्णगां लोकय भद्रकर्णीं बुद्धिं शिवां सर्वमनोरथानां सिद्धिं च यद्यस्ति मनोधिगन्तुम् धाम्नि प्रसिद्धे करवीरनाम्नि पुण्याभिधानां कृतसन्निधानां देवीं परां पश्यति यो विरक्तो मुक्तैः स पाणिग्रहणाय शक्तः ज्ञाने दृढा ते यदि कापि काङ्क्षा नानेह सम्मित्रमुदाक्षिपेमं सेवस्य देवीं तुलजापुरस्थां नैव स्वरूपादितराकिलेयं गोपालिनी वेषभृतं भजस्व लीलासखीं तां भुवनेश्वरस्य इष्टं हृदि स्थं तव हस्तगं स्यात् कष्टं च संसार भवन्न भूयः आराध्यते वैतरणीतटस्था येनेयमम्बा विरजोभिधाना आराधितं तेन समस्तमन्यत् सारोद्धरायामयमार्यगीतः सङ्गीयमानं स्थलमार्यबृन्दैर्बृन्दारकाणां सरितस्तटेऽस्ति यः कालिकां पश्यति कालकेशीं तत्रास्य कालादपि नैव भीतिः नीलाचलं सिद्धसमूहसेव्यं लीलानिकेतं प्रवदन्ति यस्याः भद्रापरा काचन गुह्यमुद्रा कामेश्वरी सा भुवनस्य मूलं माङ्गल्यगौरीपददर्शनस्य कर्ता तु भूत्वा सुकृतस्य भर्ता आचारपूतैरधिगम्यमग्र्यम् स्थानं प्रपद्येत यतो न पातः वाराणसी शुभ्रगिरेरनूनं क्षेत्रं पवित्रं भुवनत्रयेऽपि अर्थे प्रजानां विद्रुतान्न पात्रा गौरी स्वयं यत्र विशालनेत्रा वृन्दारकाराधितपादपद्मां
నందామి మామిందుసమానవక్త్రాం ఆలోక్య వింధ్యాచలవాసినీనాం నాలోచయేత్ సంసృతితో భయాని ఆనందదేహామిహ ముక్తిసంజ్ఞాం నారీం పరీరబ్ధుమనా మనుష్యః దూతిం వృణోతు ప్రమథేశ్వరస్య కాంతామవంతిం పురనాయికాం తాం యత్రాచలాచ్ఛిద్రకృతా సహాహం భ్రాత్రా ముहुः కేలితవాన్ వనేషు సంసిద్ధదేవర్షిను తం స్మరామి కైలాసమావాసగిరిం జనన్యాः పూర్ణాంబరే శీతకరేऽధికారం బిభ్రత్యగేంద్రే ధవళే సలీలా క్షేత్రేషు కశ్యాదిషు గుప్తశక్తిः గౌరీంద్రవజ్రాసు చ సన్నిధత్తాం. इति श्रीभगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे पञ्चविंशस्तबकः समाप्तः. ॐ उमायै नमः. ॐ उमायै नमः. ॐ उमायै नमः. जय कामाक्षि. ॐ श्रीमात्रे नमः. ॐ श्रीमात्रे नमः.